अचिन्त्यव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः। ओम सहनावतु सहनौ भुनक्तु सह सर्ववीर्यं वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम गुरुचरण कमलेभ्यो नमः सर्वेभ्यो देवेभ्यो नमः। श्री राम जय राम जय जय राम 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 श्री राम जय राम जय जय राम। नमो नमः मित्राणि, अद्य पुनः सूर्य सिद्धान्तस्य कक्षायां वयम् उपस्थिताः। तर्हि अद्य सूर्य सिद्धान्तस्य ये विषयाः अस्माभिः अधीताः तेषां विषये किञ्चित् उक्त्वा अग्रे चलामः। सूर्य सिद्धान्तस्य स्पष्टाधिकारे स्पष्ट ग्रहाणां स्पष्टीकरण प्रक्रियायाम् अस्माभिः यदि मंद शीघ्र परिधीनां स्पष्टीकरणं कृतं, तदनन्तरं मन्दफलस्य साधनमपि विहितं। मन्दफलस्य साधनाय तत्र सर्वादौ स्पष्ट परिधि ज्ञानं भवेत्, यतोहि तत्र स्पष्ट परिधि ज्ञानाय इत्यस्य सूत्रम् अत्र उपपादितम्। ओजुग्मान्तर गुणाभुजज्या तिज्य योद्धिता युग्मवृत्ते धननं शात् ओजादूनेदिके स्फुटम्। ओजुग्मान्तरं विषमपदान्ते समपदान्ते च यद यदमानं विहितं परिधीनां स्पष्ट परिधीनां मंद परिधीनां शीघ्र परिधीनां च तद तयोः अन्तरं क्रियते। ओजुग्मान्तर भवति तद तस्मिन् ओजुग्मान्तरे भुजज्या गुणा क्रियते तेन तिज्या मानेन विभज्यते उद्धृते सति तदा यदमानं भवति तद् फलात्मकं मानं मंदपरिधीमाने वा शीघ्रपरिधीमाने योजनीयं वा योजनीयम् इत्यस्य समाधानं प्रदत्तं। युग्मवित्ते धननं स्यात् धनं तदनन्तरं ऋणं कर्तव्यं स्यात्। ओजात् ऊनं नाम ऋणं तदनन्तरम् अधिके योजनं क्रियते, तदा स्फुटं परिधीमानं भवति। एवमेव अग्रे भुजकोटयोः आनयनं कथं भवति इत्यस्य साधनं विहितं। सर्वादौ भुजफल किं भवति, मन्दफल किं भवति तद्विषये किञ्चित् वदामि। मन्दफल नाम यदा क्रान्तिवृत्ते वास्तविक ग्रह भवति, प्रतिवृत्ते वास्तविक ग्रह भवति, परन्तु गणना क्रांतिवृत्ते क्रियते। क्रांतिवृत्ते ग्रह नास्ति, परन्तु गणना क्रांतिवृत्ते क्रियते। अतः वास्तविक ग्रह स्पष्ट ग्रह रूपेण क्रांतिवृत्ते एव कुत्र स्यात् तस्य आनयनं क्रियते। आनयनं नाम दृष्टिसूत्रद्वारा। यत्र भूकेन्द्रे वयं स्थिताः ततः वर्धितं सूत्रं वास्तविक ग्रह पर्यन्तं कर्तव्यं। वास्तविकं प्रति अस्माकं सामर्थ्यं नास्ति, परन्तु यथा अस्माभिः कल्पितं अरे मया क्रियते तत् पुस्तकं, वस्तुतः पुस्तकं तु बहु अग्रे वर्तते, परन्तु अत्रैव मया स्थातव्यम्। अतः अत्रैव पुस्तकम् अस्ति इत्यनेन एतस्मात् सम्मुखे पुस्तकम् अस्ति इत्यस्य बोधः जायते। एकवारं हास्यकणिकां श्रावयामि। एकः बालकः गुरुं प्रति वदति, गुरुजी वारं वारं पृच्छति, एतद् पुस्तकं वर्तते, पुस्तकं तु टेबल उपरि वर्तते, टेबल भूमि उपरि वर्तते,
तर्हि पुस्तकं कुत्र विद्यते? तर्हि छात्रः वदति गुरुचरणाः पुस्तकं तु टेबल् उपरि वर्तते आसत्। तर्हि तत्र टेबल् उपरि वर्तते। तदा गुरुचरणाः वदन्ति न, तथा नास्ति। वस्तुतः तु पुस्तकं तु टेबल् उपरि, टेबल् भूमि उपरि, अतः पुस्तकं टेबल् उपरि नास्ति, भूमि उपरि अस्ति। तदा बालः अपि गुरुं पृच्छति, गुरुजी अहं अहं भवतः उपरि प्रेमं करोमि, भवतः सह प्रेमं करोमि, भवान् भवत्या पुत्री सह प्रेमं करोमि, तदा अहं केन सह प्रेमं करोमि उच्यताम्। गुरुचरणाः तर्हि एतद् वर्तते गुरुत्वाकर्षणसिद्धान्तः। गुरुत्वाकर्षणसिद्धान्तः बहुवारं तत्र एतादृशी स्थितिः वर्तते। वो कहना चाहता है कि गुरुजी मैं आपकी बेटी से प्यार करता हूं। अब कैसे कहे गुरुजी मैं आपको प्यार करता हूं और आप आपकी बेटी को प्यार करते हैं, अब बताइए मैं किसे प्यार करता हूं? तो कहा भी दिया उसने। तो अभिप्राय किं वर्तते? अभिप्राय वर्तते तत्र सर्वाणि वस्तूनि कुत्रपि अस्ति, यदि तेषां स्थापनं क्रियते तद् तेषां स्थापनं तु भूमौ एव। परन्तु अत्र पश्यन्तु, अत्र संकेतेन संकेतेनैव जायते। तत् पुस्तकं वर्तते तद्वत् अत्रापि अस्माकं सामर्थ्यं यत्र वर्तते, इतः सम्मुखे यदि मेषराशि वर्तते, कियन्तः अपि दूरं वर्तते, तदा तेन किं ज्ञायते? तेन ज्ञायते यत् बहु दूरं भूत्वापि राशयः एतेषां सम्मुखे भूत्वा तदा तेषां स्थितिः अत्रैव अस्ति स्पष्टा इति अस्माभिः कल्प्यते। वस्तुतः तत् सत्यं नास्ति। यथा ग्रहणं भवति, ग्रहणं कदापि वस्तुतः भवितुं नार्हन्ति। यतोहि सूर्यः बहु दूरे, सूर्यस्य कक्षा पृथक्, चन्द्रस्य कक्षा पृथक्, भूमेः कक्षा पृथक्। तदा कथं सर्वे सर्वे एते सर्वे एकस्यां कक्षायां भवितुमर्हन्ति? परन्तु अस्माकं दृष्टिदोषः, अस्माकं दृष्टिद्वारा तद्वत् एव अस्माभिः ज्ञायते यत् एतद् वर्तते सूर्यः, एतद् वर्तते चन्द्रः। तदा अनयोः मध्ये बहु अन्तरं। परन्तु अत्र अनेन दर्शनेन किं ज्ञायते? अनयोः मध्ये अन्तरं नास्ति, ग्रहणं भवति। तद्वत् अत्र अस्ति संकेतमात्रेण, संकेतात्मकं यद् अस्माभिः वृत्तं कल्पितं तद् भवति क्रान्तिवृत्तं, राशिचक्रं। भूमौ उपविश्य परितः, भूमौ उपविश्य परितः यद् अंकनं, वक्राकार अंकनं रेखया वृत्तम् अस्माभिः निर्मितं, तत्रैव द्वादश राशीनां गणना अस्माभिः क्रियते, न तु अन्यत्र। अतः वस्तुतः राशि तु बहु दूरे, परन्तु सामर्थ्यम् अत्रैव भूमौ उपविश्य वर्तते। अतः अत्र मेषराशि, अत्र वृषराशि, मिथुन कर्क, एवमेव अत्र गणना कर्तव्या। यदि अत्र मेषराशि अस्ति, अत्र वृषराशि अस्ति, तदा मध्यम ग्रह कुत्र वर्तते? दा एतासु राशिषु कुत्रचित् मध्यम ग्रह अस्ति, परन्तु स्पष्ट ग्रह अपि अस्मिन्नेव राशिचक्रे, तत्र तस्य गणना अपि अस्मिन्नेव चक्रे क्रियते। तेन किं ज्ञायते? यत्र अहम् अस्मि इतः यत्र ग्रह दृश्यते, वास्तविक ग्रह दृश्यते, तं प्रति सूत्रं नेयम्। यत्र अहं स्थितोऽस्मि इतः वास्तविक ग्रह यद् वर्तते तं प्रति रेखा नेया। तदा या रेखा, तस्य रेखा नाम भवति दृष्टिसूत्रम्। वस्तुतः रेखा न भवति, अस्माकं दृष्टिसूत्रम् अयि भो मित्राणि, अस्माकं दृष्टिसूत्रम् एवं कार्यं करोति। एवं दक्षिण अक्षितः वामभागस्य वस्तूनि दृश्यन्ते, वाम दृष्टिसूत्रात् दक्षिणस्य वस्तूनि दृश्यन्ते। तर्हि एकवारं कृत्वापि पश्यन्तु, तदा तेन
सम्यक्तया ज्ञानं भवितुमर्हन्ति। वामभागात् दक्षिण अक्षितः वामभागे वाम अक्षितः दक्षिणभागे यानि वस्तूनि भवन्ति एतदेव अस्माकं दिष्टिसूत्रं वर्तते। तदा दिष्टिसूत्रद्वारा ग्रहस्य अवलोकनं कर्तव्यं। यत्र ग्रहस्थानं भवति ततः पर्यन्तं दिष्टिसूत्रम् अस्माभिः स्थाप्यते। अरे कैसे रेखा लगाएंगे? रेखा नहीं है वो, यथा भवन्तः तत्र सन्ति, अहम् अत्र अस्मि, तदा भवतः अभिप्रायेण मम मम पर्यन्तं भवतां दिष्टिसूत्रम् आगच्छति। मम अपि तदेव। इतः उपविश्य भवत्सु मया यद् दर्शनेन दृश्यते तद् भवति दिष्टिसूत्रम्। दिष्टिसूत्रं मन्दप्रतिवित्ते यत्र स्पृशति तत्र भवति वास्तविकग्रहस्य स्थानं। तदेव दिष्टिसूत्रं क्रांतिवित्ते यत्र स्पृशति तत्र भवति स्पष्टग्रहस्य स्थानं। रिपुदमन जी, स्पष्ट है? सोने वाले हो? नहीं नहीं। और क्या, अभी चले गए थे तुरीय में। तर्हि तत्र किं किं भवति? अत्र अनेन अस्माभिः ज्ञायते क्रान्तिवृत्ते यत्र दिष्टिसूत्रं संस्थितं तत्र भवति स्पष्टग्रहः। तद् सूत्रम् अग्रे वास्तविक प्रतिवित्ते यत्र स्पृशति तत्र भवति वास्तविकग्रहः। वास्तविकग्रहः स्पष्टग्रहयोः अन्तरं केचन एकमेव अस्ति इति उद्घोषयति, परन्तु एकमेव नास्ति। वास्तविकग्रहः तु प्रतिवित्ते नाम चन्द्रविमण्डले वा ग्रहविमण्डले, चन्द्रविमण्डले, भौमविमण्डले वा अन्येषामपि मण्डलानि भवन्ति। प्रतिवित्तं विमण्डलमेव भवति। विमण्डलस्य ज्ञानाय, सम्यक् ज्ञानाय द्विधा तस्य विमण्डलस्य स्थितिः भवति। तद् विषये अपि अग्रे कदाचित् भविष्यति एव। अतः स्पष्टग्रहः अस्माभिः ज्ञातः। स्पष्टग्रहः कुत्र भवति? क्रान्तिवित्ते। तस्य ज्ञानं कथं भवति? ततः यावत् अग्रे पृष्ठे वा मध्यम ग्रहः भवति तावदेव अन्तं भवति मन्दफल। मन्दफल भुजात्मकं भवति। भुजस्य ज्या भुजज्या, अतः तस्य नाम भवति मन्दफलज्या। मन्दभुजज्या अपि तस्य नाम ग्रहणं कर्तुं शक्यते। यदि भुजज्या अस्ति लम्ब क्षितिजात्मकं भुजज्या, तदा यदि यस्मिन् पादे मन्ये भुजज्या, मन्दफलस्य भुजज्या विषमे पादे अस्ति, तदा तत्र भवति गतांशाः भुजांशाः। भुजांशानां ज्या भुजज्या इत्युक्ते मन्दफलज्या। ये तस्मिन् पादे गम्यांशाः वर्तन्ते तेषां ज्या गम्यांशज्या नाम कोटिज्या इति भवति। गम्यांशानां ज्या कोटिज्या भवति इति प्रथमे पादे एव वा विषमपादे। अतः ये मन्दफलस्य भुजज्यायाः साधनं कथं भवेत्, मन्दफलस्य कोटिज्यायाः साधनं कथं भवेत् इत्यस्य सूत्रं भवति ऊनपञ्चाशत् श्लोकसङ्ख्यायां। अत्र ध्यानेन पश्यन्तु। तत्र किमुच्यते? तद्गुणे भुजकोटिज्ये। तद्गुणे नाम एतस्मात् प्राक् मंदस्पष्टा परिधि ज्ञाता, शीघ्रस्पष्टा परिधि ज्ञाता। मंदस्पष्टा परिधि, शीघ्रस्पष्टा परिधि तत्र अस्माभिः ज्ञाता। तस्मिन् माने भुजज्यायमानेन गुण्यते। भगणांशेन विभाजिते सति तदा तद् किं भवति? भुजज्याफलम्। भुजज्याफलं भवति। कोटिज्याफलं फलाय किं क्रियते? यदा स्पष्ट मंद परिधि भवति तस्मिन् स्पष्ट परिधौ कोटिमानेन संगुण्य भगणांशेन विभाजिते सति भवति
मंदफलस्य मंदफलस्य कोटिज्या साधनम। मंदफलस्य भुजज्या साधनम कथम? यदा मंदस्पष्ट मंदस्पष्ट परिधि वर्तते तस्मिन् परिधौ तस्यां परिधौ भुजज्यामानेन संगुण्य षष्ट्याधिकत्रिशतम् इत्यनेन विभक्ते सति तदा यदमानं भवति तदमानं भवति भुजफलमानं मंद भुजफलमानं। तद अतः द्वितीय पंक्तौ किं लिखितं? तद भुजज्या फलधनुर्मान्दं लिप्तादिकं फलं तद फलं चापात्मकं भवति। तस्य फलस्य चापः यः भवति तद् भवति लिप्तादिकं फलं कलात्मकं फलं भवति। अतः मंदफल राश्यात्मकं भवति, अंशात्मकं भवति, कलात्मकं वा भवति इति प्रश्नः समुदेति चेत् तदा तस्य समाधानं भवति मंदफलम सर्वदा लिप्तादिकम एव भवति। अरे इसका मान कलादि से ज्यादा नहीं होगा रिपुदमन, 100 नहीं। पूरी देख किताब में देख रहा था। हाँ, तर्हि कलादि फलम भवति मंदफल कलादिकम फलम भवति चापात्मकम। चापात्मकम यतोहि मंदफल तु चापात्मकमेव भवति। तस्य जा मंदफलज्या यत्र परम अंतरम भवति मित्राणि, यत्र परम अंतरम भवति तत्र भवति तत्र अंतरम भवति। तेन किं ज्ञायते? तेन ज्ञायते यत् मंदान्त्यफलज्या। मंदान्त्यफलज्या नाम स्पष्टतः मध्यमग्रहयोः परमान्तरं यदि भवति, स्पष्टतः मध्यमग्रह अनयोः मध्ये परम अंतरं यत्र भवति तस्यैव संज्ञा फलस्य संज्ञा भवति मंदान्त्यफलज्या। तद्वत् शीघ्रप्रतिवृत्ते अपि शीघ्रप्रतिवृत्ते मध्यमग्रह स्पष्टग्रहयोः मध्ये यावत् परमान्तरं भवति तावदेव भवति शीघ्रान्त्यफलज्या। अवगतं वा त्रिपुरमुनि? तेन तेन फलज्यायाः ज्ञानेन मंदफलज्यायाः ज्ञानेन शीघ्रफलज्यायाः ज्ञानेन तस्य चापः साधनीयः। चापः कथं ज्ञायते? यथा यथा पृष्ठे अस्माभिः श्लोकसङ्ख्यायां तत्र यत्र अभीष्टचापस्य आधारेण ज्या साधनं यत्र अस्माभिः अधीतं तद्वत् अभीष्टचापः अस्ति। चापस्य ज्या साधनं यत्र श्लोक संख्या 31 32 श्लोक संख्यायां तत्र अस्माभिः प्राप्तं। यदि मंदफलं कलात्मकं भवति, मंदफलज्या कलात्मकं भवति, तस्य ज्यायाः माने तत्र पंचविंशत्याधिक 200 विभक्ते सति तदा यद लब्धं भवति तद गतज्यापिण्डकम्। अत्र श्लोक संख्या 31 श्लोक संख्याया तस्य ज्ञानं भवेत्। तद् करोतु एकवारं। तद् क्रियते चेत् यदि कुत्रचित् क्लेशः अनुभूयमानम् अस्ति चेत् तदा अहं वदामि। तर्हि परम अंतरं कुत्र अस्ति? परम अंतरं भवति यतोहि दृष्टिसूत्रं भूकेन्द्रात् क्रियते चेत् भूकेन्द्रात् मंदप्रतिवृत्ते ग्रहस्थानपर्यन्तम् अस्माभिः यत् सूत्रं क्रियते तदा भूकेन्द्रदृष्टिसूत्रं यथा सूत्रं क्रियते। यदि प्रतिवृत्तस्य केन्द्रं भवति केन्द्रमेव इति अस्माभिः लिखितम्। प्रतिवृत्तस्य केन्द्रं भवति केन्द्रम्। यदि केन्द्रात् इत्युक्ते मंदप्रतिवृत्तस्य केन्द्रात् ग्रहं प्रति यदि सूत्रं क्रियते तदा केन्द्रदृष्टिसूत्रं तस्य संज्ञा भवति। अन्योः मध्ये यदा परमन्तरं कदा भवति? परमन्तरं भवति यदि भूकेन्द्रात् ग्रहस्थानं मध्यम ग्रह वास्तविक ग्रहस्थानं यत्र दृश्यते
केन्द्रात् वास्तविक ग्रह स्थानम अन्यत्र सर्वाधिक अंतरेण दृश्यते तदा तयोः भूकेन्द्राभिप्रायिक केन्द्राभिप्रायिक वास्तविक ग्रहयोः परमंतरम यदि दृश्यते वा मंदफलस्य अंतरम यदा परमं दृश्यते तदा एव भवति मंदान्त्यफलज्ञा शीघ्रप्रतिवृत्तेऽपि तद्वत् कर्तव्यम्। अयि भो मित्राणि, अत्र किमुच्यते, अत्र शीघ्रफलस्य शीघ्रान्त्यफलज्ञापि अनेनैव प्रकारेण अस्माभिः ज्ञाता। अनेन अधिकतम फलं कुत्र अस्ति तद् समाधानं प्रदत्तम्, परन्तु न्यूनतम अंतरम कुत्र अस्ति तद् तस्मिन् विषये समाधानम् अत्र न उपदिष्टम्। कुत्र अभावः अस्ति तदपि न उक्तम्। अत्र एतस्मिन् विषये उच्यते यदा उच्चतुल्य मध्यम ग्रह स्यात्, यदि उच्चतुल्य मध्यम ग्रह स्यात् तदा भूकेन्द्रात् यदि सूत्रम दृष्टि सूत्रम क्रियते, भूकेन्द्र दृष्टि सूत्रम यदा क्रियते तद सूत्रम प्रतिवित्ते यत्र लगति तत्र भवति उच्च ग्रहस्य स्थानम्, ग्रहस्य उच्च स्थानम्। तदेव सूत्रम क्रांतिवित्ते यत्र स्पर्शति तत्र यदि मध्यम ग्रह स्यात् तदा मध्यम ग्रह एव स्पष्ट ग्रह इति आदेशः शास्त्रवचनम्। स्पष्ट हुआ कि नहीं माधवन महोदय? स्पष्टम न वा? अस्तु, धन्यवादः। भूकेन्द्रात् दृष्टिसूत्रम उच्चम प्रति नीयते, यदि उच्चतुल्य मध्यम ग्रह स्यात्, उच्चतुल्य यदि मध्यम ग्रह स्यात् तदा स ग्रह मध्यम ग्रह न भवति, स एव ग्रह उच्च ग्रह भवति, क्षमामि, स एव ग्रह स्पष्ट ग्रह भवति। मध्यम स्पष्ट ग्रहयोः अभेदः तत्र भवति। अनयोः मध्ये किंचिद अंतरम, ततः किंचिद अंतरम वर्धिष्यमाणं भवति। यत्र ग्रहस्य मध्यमा गति एव स्पष्टा गति भवति तद् भवति गति उच्चतुल्य एव मध्यम ग्रह स्यात् तदा स्पष्ट ग्रह अपि तद्वत् एव भवति। तदा ग्रहस्य स्थिति गति मध्यमा भवति, मध्यमा गति समागति भवति। मध्यमा तो भवत्येव, समागति तस्य संज्ञा दीयते। समागति अपि अस्माभिः ज्ञातं, परम अंतरम कुत्र अस्ति तदपि अस्माभिः ज्ञातं। तदा मध्यागति कुत्र भवति तद् विषये अपि अस्माभिः श्रुतं। समगति यथा वर्तते, एवरेज गति यदा भवति तदा एव तस्य ज्ञानम् अनेन अस्माभिः प्राप्तमेव। अयि भो मित्राणि, इत्यारभ्य अग्रे गणना अस्माभिः क्रियते। अग्रे किं स्यात्, अग्रे गणनायाः क्रमः अग्रे गच्छति। तदा तत्र मकरादि कर्कादि केन्द्रे कोटिफल संस्कारः क्रियते। तदा तस्य ज्ञानं कथं भवेत्, श्लोक संख्या 40 मध्ये पश्यामः। शीघ्रं कोटिफलं केन्द्रे मकरादौ धनं स्मृतं संशोध्यं तु त्रिजीवायां कर्क्यादौ कोटिजं फलं तद्बाहु फलवर्गज्ञान मूलं कर्णचलाभिधः। अत्र किमुच्यते, अत्र उच्यते शीघ्रं कोटिफलम्। शीघ्रकोटिफलं यद् वर्तते तद् केन्द्रे मकरादौ, यदि केन्द्रं मकरादौ अस्ति अर्थात मकरादारभ्य षड्राशि अभ्यन्तरे, मकरादारभ्य मकर कुंभ मीन मेष वृष मिथुन एतासु राशिषु यदि केन्द्रं स्यात्, किं लिखितम्,
एकस्यां रेखायां भवति तर्हि मध्यम स्पष्टकर्योः अभेद अपि इदं सत्यं न समीचीनम्। अवगतम् इत्यस्य सत्यापनं भवद्भिः कृतं। सत्यम्। शीघ्रं कोटिफलं केन्द्रे मकरादौ धनं स्मितम्। यत् कोटिफलं भवति शीघ्रकोटिफलं तस्य योगः कदा क्रियते वियोगः कदा क्रियते तस्य योजनं कुत्र भवति वियोजनं कुत्र भवति तद्विषये अत्र उपस्थाप्यते। शीघ्रं कोटिफलं केन्द्रे मकरादौ धनं स्मितम्। मकरादौ धनं स्मृतं भवति। मकरादौ धनं क्रियते कदा केन्द्रे यदि मकरादौ स्यात् मकरादौ केन्द्रे स्यात् तदा धनं स्मृतं। किं धनं स्मृतं कोटिफलं धनं स्मृतं। शीघ्र कोटिफलं धनं अरे भाई सीधी बात है, जब मकरादि में केंद्र होगा तो फिर जो शीघ्र कोटिफल है इसको जोड़ेंगे। अब कहाँ जोड़ेंगे मध्यम ग्रह में ही जोड़ेंगे। संशोध्यम तु त्रिजीवायाम, तो इसी को त्रिजीवा में घटा देंगे, त्रिज्या मान में घटा देंगे। कब त्रिज्या में। अब इसको कहाँ जोड़ेंगे बता दिया। त्रिजीवायाम धनम त्रिज्यायाम, त्रिज्या माने कोटि फलम योज्यते। कदा कोटि फलम त्रिज्यायाम योज्यते तद यदा केंद्रम केंद्रे मकरादौ स्यात्। मकर कुंभ मीन मीन मेष वृष वृषभ एतासु षड्राशिषु यदि केंद्रम स्यात् तदा किं क्रियते अर्थात मध्यम ग्रह शीघ्रोच्चात् विशोधनेन यद केंद्रम अस्ति तद केंद्रम यदि षड्राशितः नवराशितः अधिकं स्यात् त्रिराशितः न्यूनं स्यात्। नवराशितः अधिकं वा त्रिराशितः न्यूनं यदि स्यात् किं तद मानं मानं कोटिमानं तदा तदा किं भवति केन्द्रं मकरादौ भवति। मकरादौ कदा भवति नवराशिताधिकं स्यात् तदा मकरादौ। मकर कुंभ मीन पर्यन्तं तु जातम्, परन्तु मिथुन राशि यदा वर्तते ततः प्राक् भवेत्। अर्थात केन्द्रमानं यदि शून्य राशितः त्रिराशि अभ्यन्तं स्यात् वा नवराशितः अधिकं यदि केन्द्रं स्यात् तदा मकरादौ तस्य स्थितिः भवति। यदि मकरादौ शीघ्र कोटि फलस्य स्थितिः स्यात् तदा तद्मानं धनं स्मृतं धनं क्रियते। कुत्र धनं क्रियते त्रिजीवायां। त्रिज्यायाः माने 3438 माने एतस्य योगः क्रियते। परन्तु संशोध्यं तु त्रिजीवायां कर्कादौ कोटिजं फलम्। यदि यदि शीघ्र केन्द्रस्य कोटि त्रिराशितः नवराशिं यावत् यदि स्यात् तदा तद्कोटिजं फलं त्रिज्यायां विशोधनीयम्। तदा विशोधनेन तदमानम् अस्माभिः प्राप्तम्। अरे सामान्य सी बात है। क्या सामान्य बात है? शीघ्र फल की जो कोटि होगी, शीघ्र फल की कोटि की जो ज्या होगी, शीघ्र फल कोटि ज्या जिसको कहते हैं, यदि मकरादि केंद्र हो तो शीघ्र फल की कोटि ज्या फल को जोड़ देंगे त्रिज्या में। यदि वहीं शीघ्र फल की कोटि ज्या केंद्र यदि मकर का आदि में होगा तो उसी मान को घटा देंगे। इस प्रकार से जोड़ना और घटाना है। अब आगे चले। तद बाहु फल वर्गक्यान मूलम कर्णश्चलाविदः। तद बाहु नाम तस्य शीघ्र फलस्य बाहु अर्थात भुज फलक
तस्य वर्गैक्य वर्गैक्यान् वर्गानाम् ऐक्यं कृत्वा तस्य मूलं क्रियते। मूलं नाम वर्गमूलं क्रियते। स्क्वायर रूट। यदि मूलं क्रियते चेत् तदा करणश्चलाभिधः। करण नाम करणः भवति चल अभिधः। चल नाम शीघ्रं लिखतु। चल नाम शीघ्रं। चल नाम शीघ्रम्। अत्र पुनः एकवारं पश्यतु। अत्र किं क्रियते? यदि यदि केन्द्रं मकरादौ स्यात् तदा शीघ्रफलस्य कोटिज्यामानं त्रिज्यामाने योजनीयम्। यदि शीघ्रफलं फलस्य केन्द्रं यदि कर्कादौ स्यात् तदा तस्य कोटिज्याफलं त्रिज्यीवायां विशोधनीयं संशोधनीयम्। तदा श्लोक संख्या 40 मध्ये एतद् विषयस्य उपस्थापनम्। परन्तु श्लोक संख्या 140 इत्यस्य प्रथमा पंक्ति या वर्तते तत्र किम् उपस्थापितं? तत्र उपस्थापितं तद् बाहुफलवर्ग्यान्। तद् नाम शीघ्रफलस्य बाहु भुज यद् वर्तते तस्य फलस्य तस्य अपि फलं भवति, कोटिज्यायाः अपि फलं भवति। तस्य फलस्य वर्गैक्यान् वर्गं कृत्वा वर्गस्य योगं कृत्वा मूलं क्रियते। सामान्य सा पाइथागोरस का सूत्र है, आधार का वर्ग प्लस लंब का वर्ग पूरे का अंडर रूट बराबर कर्ण। कर्णस्य सूत्रं किम् अस्ति? कर्णस्य बेस स्क्वायर प्लस हाइट, स्क्वायर ऑफ द हाइट प्लस बेस, स्क्वायर ऑफ द बेस अंडर रूट। प्लस हाइट स्क्वायर अंडर रूट तद्वत् अत्र उच्यते। अवगतं वा सुधीश महोदय? तत् अवगतम्? आमाम्। एतस्य उपपत्तौ अपि किमपि विशेषेण लिखितं। भूगर्भात् शीघ्रप्रतिवृत्तस्थ ग्रहावधि सुत्तं शीघ्रकर्णम्। अत्र कुत्राचित् परीक्षायाम् आगच्छति माधवन महोदय अंकद्वयात्मकं कृते, तर्हि शीघ्रकर्णः कः वा चलकर्णः कः? चलकर्णः एव भवति शीघ्रकर्णः। अतः तत्र कन्फ्यूजन मा भवतु। तर्हि तस्य सूत्रं किमस्ति? भूगर्भात् शीघ्रप्रतिवृत्तस्थ ग्रहावधि सूत्रं यदा क्रियते तद् सूत्रं भवति शीघ्रकर्णः। शीघ्रकर्णः तस्य आनयनार्थं नीचोच वृत्तभङ्ग्या त्रिज्याकोटिफलयोः संस्कारेण स्पष्टा कोटि कृता। अनेन स्पष्टा कोटि यत्र अस्माभिः ज्ञायते, यदि स्पष्टा कोटि ज्ञायते तदा तस्याः स्पष्टकोटेः भुजफलस्य च वर्गयोगानुमूलं कृत्वा करणः ज्ञायते। स्पष्टमेव। उच्चात् उभयत्तर मकरादि केन्द्रम्। उच्चात् उभयत्तर राशित्रयं मकरादि केन्द्रम्। यतोहि पूर्वमेव मया उपस्थापितं, यदि केन्द्रं त्रिराशितः न्यूनं तदा एवं नवराशितः अधिकं स्यात् तदा मकरादौ केन्द्रम् अस्ति। नीचात् उभयत्तर राशित्रयं कर्कादि केन्द्रम्। नीचात् किम् अस्ति? उभयत्तर राशित्रयं। नीच वर्तते कर्कराशौ। कर्कात् त्रिराशौ, क्षमामि, उच्च यदि मेषे भवति तदा नीचः भवति तुलायां। तुलाराशितः त्रिराशि प्राक् त्रिराशि पश्चात् च तावदेव भवति कर्कादि केन्द्रम्। यदि कर्कादि केन्द्रं स्यात् तदा कर्कादि केन्द्रे
त्रिजीवायां विशोधनीयं तदा ऋणं क्रियते। अतः सोच यदा उच्चात् उभयत्रदाशीतर्याभ्यन्तरे यदि ग्रहः भवति तदा भूकेन्द्रात् कक्षावितस्तमध्यं ग्रहावधि त्रिज्यासूत्रे कोटिफलज्यायोगेन भूगर्भात् भुजफल मूलान्तं स्पष्टाकोटि भूमेः तुल्या भवति। एतस्य अभिप्रायः यद्वर्तते यथा मकरादि केन्द्रं भवति तदा भूकेन्द्र कक्षावितस्तमध्यं ग्रहावधि यदा वर्तते ततः त्रिज्यासूत्रे कोटिफलस्य योगः क्रियते। तदा किं भवति भूगर्भात् भुजफल यद् वर्तते अनयोः वर्गयोः मूलं कृत्वा तदा स्पष्टाकोटि तदा अस्माभिः करणस्य ज्ञानं क्रियते। आधार का वर्ग प्लस वर्ग का वर्ग होल स्क्वायर अत्र उच्यते। यदि स्पष्टाकोटि भुजफलस्य च वर्गयोगान् मूलं कर्णं भवति इति अत्र उपस्थापितम्। यदा नीचात् उभयत्र राशितर्याभ्यन्तरे अर्थात् कर्कादि केन्द्रे ग्रहः स्यात् तदा त्रिज्याकोटिफलवर्गयोः वियोगेन स्पष्टाकोटिः जायते। तस्याः स्पष्टकोटेः भुजफलस्य च वर्गख्यान् मूलं करणः। अत्र अनेनैव प्रकारेण चलखण्डस्य ज्ञानम् अत्र अस्माभिः प्राप्यते। यदि शीघ्रफलस्य करणस्य ज्ञानम् अत्र अस्माभिः विहितं तदा कुजादीनां शीघ्रफलानि कथं ज्ञातानि भवन्ति इत्यस्य समाधानम् अग्रे श्लोकसङ्ख्यायाम् उपस्थापितम्। तिज्याभ्यस्तं भुजफलं चलकरणविभाजितम्। एतस्मात् प्राक् चलकरणस्य साधनं विहितम्। आधार स्क्वायर प्लस लंब स्क्वायर होल अंडर रूट अनेन किं प्राप्तं चलकर्णः शीघ्रकर्णः अस्माभिः प्राप्तः। तदा कुजादीनां शीघ्रफलानि कथं ज्ञातानि तदा तस्मिन् विषये उच्यन्ते तिज्यामानेन भुजफल इत्यस्य गुणनं क्रियते। तिज्यामाने भुजफलस्य गुणनं भवति तदा तस्मिन् गुणनफले चलकर्णेन विभाजिता नाम करणस्य आधारेण भागः दीयते। तदा लब्धचापस्य लिप्तादिफलं शीघ्रं फलम् इदं स्मृतम्। अनेन शीघ्रफलस्य साधनं भवति। श्लोक संख्या 38 आरभ्य 42 श्लोक संख्यायाः प्रथमपङ्क्तिं यावत् मंदफल शीघ्रफल साधनं विहितम्। ये बहुत महत्वपूर्ण विषय है, वेरी इंपॉर्टेंट। परीक्षायाः दृष्ट्यापि ज्ञान दृष्ट्यापि यदि मंदफल शीघ्रफलस्य साधनम् अस्माभिः न ज्ञायते तदा अग्रे विषयस्य अस्पष्टता स्यात् एव। अतः एतस्य समाधानं सम्यक्तया भवेत् इति धिया गणना स्वयमेव कर्तव्या। गणनां कृत्वा यदि तत्र सन्तोषः जायते तेन सन्तोषेण एव अग्रे गमनम् अस्माभिः भवति। अतः कुजादीनां शीघ्रफलानि कथं साधितानि एतस्मिन् विषये पुनः उपस्थापयामि। तिज्याभ्यस्तं भुजफलं तिज्यामानेन गुण्यते। अभ्यस्तं नाम गुणनं। तदा यद् भवति गुणनफलं तिज्यामानस्य भुजफलस्य तदा तस्मिन् माने चलकर्ण विभाजितम्।
चलकर्णेन विभज्यते। चलकर्ण नाम शीघ्रकर्णम्। शीघ्रकर्णेन विभाजिते सति तदा यदमानं भवति लब्धस्य चापादिकं लिप्तादिमानं यद् फलं यद्वर्तते तदेव फलं भवति शीघ्रफलम् इति। शीघ्रफलं स्मृतम् इति ज्ञातव्यम्। अत्र अस्माकं पार्श्वे सूर्याद् आरभ्य शनिं पर्यन्तं सर्वेषां ग्रहाणां मन्दफलानि कथं साधितानि तस्य सूत्रम्। एवमेव भौमादि पंचताराग्रहाणां कृते कथं शीघ्रफलस्य साधनं क्रियते, कथं मन्दफलस्य साधनं शीघ्रफलस्य साधनं तदस्माभिः क्रियते। तद् अनेन प्रकारेण अस्माभिः यद् ज्ञातं मन्दफल शीघ्रफलयोः ज्ञानं यदि भवति तदेव अग्रे चालनं भवितुमर्हति। यदि ये गणित समुत्सुकाः न भवन्ति, ते ये गणिते समुत्सुकाः भवन्ति तेषां कार्यं यथा वर्तते तस्मिन् कार्ये तेषां दर्शनं ये न जानन्ति तेषां दर्शनं वारं वारं पठति चेत् तदा तत्र ज्ञानं भवति। इसको बोलते हैं कॉम्पिटिटिव जेलसी। जब आपने कोई काम कर दिया दूसरा उस काम को देखता तो जल्दी याद होता है। अतः स्वस्य टिप्पणी पुस्तिकायां यद् लिखितं तदपेक्षया अन्ये अन्ये ये वर्तन्ते तेषां टिप्पणी पुस्तिकायां यद् लिखितं तेन अधिकं ज्ञानं भवति। एक्सचेंज द बुक, it is a concept of the change the notes। जब नोट्स चेंज करते हैं उसमें हानि लाभ दोनों होता है। ये जो श्लोक होते हैं वो तेज हो जाते हैं, तेज श्लोक भी हो सकते हैं, परंतु तेज को और तेज होना है ये संकल्प के साथ यदि वह टिप्पणी पुस्तिका देता है तो जरूर दोनों के लिए कल्याणकारी है। एक्सचेंज द नोटबुक। सुधीश महोदयेन यद् संपादितं यस्य विषयस्य ज्ञानं तद् अन्येषां पार्श्वे प्रेषणीयम्। अन्ये रिपुदमन माधवन महोदय आचार्याः रविवामन महोदयाः तर्हि एभिः यद् कृतं तद् अन्येषां कृते दातव्यम्। तेन किं ज्ञायते, तेन अस्माकं ज्ञानस्य पुष्टता भवति, एक्सचेंज भवति, क्रॉस वेरिफिकेशन। अतः यदा अन्येषां टिप्पणी पुस्तिकायां पठामः तदा सम्यक् ज्ञानं भवितुमर्हति। मम हैबिट आसीत्, वर्तते, न आसीत्, वर्तते एव अधुनापि। पिक्चर चलचित्रं दर्शनाय मम इच्छा बहुधा वर्तते एव। अहं यदा शुक्रवासरे चलचित्रे यदा चलचित्रम् आगच्छति तस्मिन्नेव फर्स्ट शो पश्यामः इत्यस्य मम जिज्ञासा सर्वदा एव आसीत्। अतः लक्ष्मणपुर परिसरे यदा अहम् अध्ययनकाले आसं तदा प्रथम शो दृष्ट्वा तत्र गमनं भवेत्, परन्तु यस्मिन् दिने शुक्रवासरे फर्स्ट शो मया दृश्यते तदा कक्षायां तु उपस्थिति नास्ति। तदा यदा शो दृष्ट्वा चलचित्रं दृष्ट्वा गृहे आगमनं भवति तदा साक्षात् अहं यानि मम मित्राणि सन्ति तेषां गृहे गत्वा चायं पिबामि इत्यस्य जिज्ञासाम् उपस्थाप्य साक्षात् एव तेषां टिप्पणी पुस्तिकां नीत्वा पश्यामि। तर्हि गुरुभिः किं पाठितम्, अद्य गुरुभिः किं पाठितं, चलचित्रमपि पश्यामि, गुरुभिः यद् पाठितं तदपि ज्ञास्यामि इति संकल्पः आसीत्। तेनेव तस्यां टिप्पणी पुस्तिकायां यत्किमपि लिखितं, यत्किमपि तैः संपादितं तद् अवलोक्य महान् सन्तोषः जायते। तावत्पर्यन्तमेव महान् सन्तोषः भवति। सुधीश महोदय यथा समयं प्रेषयति पूर्वेषु दिनेषु समां प्रेषयति। सुधीश महोदय अन्येषां कृते अपि प्रेषणीयं, केवल माधव महोदयं प्रति एव भवतः कृपा वर्तते, अन्येषाम् उपरि कृपा नास्ति इति सर्वेषां
सहपाठीनां जिज्ञासा। माधवन महोदयः किं वक्तुम् इच्छन्ति तेषां भावः अपि मुखात् एव स्वीकुर्मः। वदन्तु माधवन महोदय। सः दत्तवान्, सुधीश महोदयः प्रेषितवान् मां प्रति। केवल भवतः कृते एव प्रेषितवान्, अन्येषां कृते प्रेषितं न वा? अरे केरलीय भवान् तु अन्येषां कृते अपि कृपा कटाक्षः भवेत्। अस्तु, हास्याय मया उक्तं यतोहि सुधीश महोदय बहु समीचीनतया कार्यं करोति। इतोपि एतस्मात् प्राक् अपि कक्षायाः गम्भीर केवल एतेषाम् एकाकी भूत्वा एव कक्षा बहुवारं श्रुतम्। अधुना अपि एतेषां दृष्टि यत्र वर्तते सूर्यसिद्धान्तस्य यद् रहस्यं वर्तते तस्य प्राप्ति कथं भवेत्, तर्हि प्राप्ति भवेतेव इत्यस्य एतेषां प्रयासः बहु समीचीनं, श्लाघनीयोऽयं प्रयासः। अत्र मन्दफलमपि साधनं कृतं, शीघ्रफलसाधनमपि कृतम्। अधुना संस्काराः कथं क्रियते मध्यम गृहे एतेषाम् आरम्भः अत्र भवति। तदा पश्यामः तावत् एतद् आद्ये कुजादीनां चतुर्थे चैव कर्मणि मान्दं कर्मेकमर्केन्दोर्भौमादीनां मथोच्यते शीघ्रं मान्दं पुनर्मान्दं शीघ्रं चत्वार्यनुक्रमात्। एतद् 240 श्लोक संख्यायाः द्वितीया पंक्ति, 340 श्लोक संख्या। अत्र कथं संस्काराः क्रियन्ते, मन्दफल साधनम् अस्ति, शीघ्रफल साधनम् अस्ति, परन्तु तेषां मन्दफल शीघ्रफलयोः आधारेण ग्रहाणां स्पष्टीकरणं कथं भवेत् इत्यस्य शङ्कायाः समाधानम् अत्र उपस्थाप्यते। तदा एतस्य ज्ञानाय अस्माकं पार्श्वे किं किं भवेत्, शीघ्रफल साधनं भवेत्, मन्दफल साधनं भवेत्, मध्यम ग्रह भवेत्। यदि मध्यम ग्रह अस्ति तदा शीघ्रफलस्य तस्मिन् योगः वियोगः वा क्रियते, तस्य समाधानम् उच्यते। अत्र संस्कारः यस्मिन् योगः वियोगः, अरे जहां पर जोड़ा और घटाया जाए उसी को संस्कार कहते हैं, उसी को संस्कार कहते हैं। कुछ पाकर खोना है, कुछ खाकर पाना है, जीवन तो बस एक यही आना और जाना है। जाना है, एक प्यार का नगमा है, मौजों की नगमा है जीवन तो बस एक यही आना और जाना है। अत्र यत्र ह्रासः वृद्धिश्च भवति, यत्र योजनं वियोजनं वा भवति, तस्य कृते संस्कार शब्दः प्रयुज्यते। मन्दफल शीघ्रफलयोः संस्कारः कथं क्रियते तस्य समाधानम् अत्र उपस्थाप्यते। एतदाद्ये कुजादीनां चतुर्थे चैव कर्मणि मान्दं कर्मेकम् अर्केन्दोर्भौमादीनाम् अथुच्यते। एतदाद्ये कुजादीनां चतुर्थे चैव कर्मणि उक्तम्। अतः किं क्रियते, कुजादीनां भौमादि पंचतारानां सर्वादौ चतुर्थे कर्मणि उच्यते। कथम एतेषां चतुर्थे कर्मणि क्रियते। तदनंतर भौमादि सूर्य चंद्रयोः कृते कथम मान्दं कर्मेकम् अर्केन्दोः, अर्क इंदोः केवल एक संस्कारः मन्दफल संस्कारः एव क्रियते। ध्यानेन शृण्वन्तु। मान्दं कर्मेकम् अर्केन्दोः, अर्किन्दोः कर्म एकं मान्दं, केवल मन्दफल संस्कारः एव क्रियते अर्क इंदोः कृते। भौमादीनामथोच्यते, भौमादि पंचताराग्रहाः ये वर्तन्ते
तेषां कृते अधुना उच्यते शीघ्रं सर्वादौ मध्यम गृहे क्रमः लेखनीयं टिप्पणीपुस्तिकायां मध्यम सूर्यः लिखतु टिप्पणीपुस्तिकायां मध्यम सूर्यः प्लस माइनस मध्यम सूर्य प्लस माइनस मंदफलम इज इक्वल टू स्पष्ट सूर्यः एवमेव मध्यम चंद्रः प्लस माइनस मंदफलम इज इक्वल टू चंद्रस्पष्टः चंद्रस्पष्ट सूर्यस्पष्टयोः सूत्रं समानौ भवतः केवल अनयोः केवल मंदफल संस्कारः क्रियते अधुना भौमादि पंचताराग्रहाणाम् उच्यते यदि भौमादि पंचताराग्रहाणां मध्यमा स्थिति अस्माभिः प्राप्ता तस्मिन् माने सर्वादौ शीघ्रफलं फलस्य संस्कारः क्रियते अधुना उच्यते तेषां कथं गणना क्रियते शीघ्रं मान्दं पुनर्मान्दं शीघ्रं चत्वारि अनुक्रमात् चतुर्थे कर्मणि यदा भवति चत्वारि कर्मणि यदा भवति तेषां क्रमः अत्र निर्धारितः सर्वादौ शीघ्रफलस्य संस्कारः क्रियते मध्यम ग्रहे सर्वादौ शीघ्रफलस्य संस्कारः क्रियते न तु मंदफलस्य अतः भौमादि पंचताराग्रहाणां कृते आदौ एव शीघ्रफलस्य साधनं क्रियते ततः पश्चात् मंदफलस्य साधनं क्रियते न तु आदौ एव मंदफलस्य संस्कारः अतः यदि भौमादि पंचताराग्रहाणां कृते शीघ्रफलस्य साधनं विहितं प्राप्तं वा तस्य संस्कारः कथं क्रियते तस्य उपस्थापनम् अत्र भवति शीघ्रफलस्य संस्कारः सर्वादौ मान्दं तदनन्तरं मंदफलस्य संस्कारः पुनः मान्दं पुनः मंदफलस्य संस्कारः शीघ्रं पुनः शीघ्रफलस्य संस्कारः चत्वारि अनुक्रमात् एतानि चत्वारि अनुक्रमात् अनुक्रमेण नाम यः क्रमः अत्र निर्धारितः तम् अनुपालनीयम् सर्वादौ शीघ्रफल संस्कारः भौमादि पंचताराग्रहाणां कृते तदनन्तरं मंदफलं तदनन्तरं पुनः मंदफलं तदनन्तरं पुनः शीघ्रफलम् एतस्य प्रयोजनं किमर्थं शीघ्रफलं साधनं कृत्वा मान्दं क्रियते अत्र ध्यानेन शृण्वन्तु मित्राणि यदा मध्यम ग्रहे शीघ्रफलस्य साधनं क्रियते तदा किं प्राप्यते तदा प्राप्यते मध्यम ग्रहे शीघ्रफलस्य योजनं वियोजनं वा अर्थात् संस्कारः क्रियते तदा स ग्रहः भवति शीघ्रफल संस्कृत ग्रहः लिखतु टिप्पणी पुस्तिकायां मध्यम ग्रह प्लस माइनस शीघ्रफलम इज इक्वल टू शीघ्रफल संस्कृत ग्रह एक बार पुनः मध्यम ग्रह प्लस माइनस शीघ्रफलम इज इक्वल टू शीघ्रफल संस्कृत ग्रह तदा एतेन शीघ्रफल संस्कृत ग्रहेण अधुना मंदफलस्य साधनं क्रियते एतदेव मध्यम ग्रह इति मत्वा अब देखिए किसी ने पूछा कि वह क्या है यह स्थान कहाँ है एक ने कहा कि वहां चले जाना वहां से पता चल जाएगा वहां गए अब वहां से कहा कि वहां चले जाना वहां से पता चलेगा वहां गए फिर पता चला कि वहां से वहां चले जाना वहां मिलेगा फिर वहां गए फिर वहां से पता चला कि नहीं वहां जाना है वहां मिलेगा तो हर बार हमारा स्टार्टिंग पॉइंट अलग अलग है
प्रत्येकवारम् अस्माकं स्टार्टिंग पॉइंट अन्वेषणाय पृथक् पृथक् स्यात्। अत्रापि तद्वत् स्थितिः। यदा मध्यम ग्रह अस्ति तस्मिन् मध्यम ग्रहे शीघ्रफलस्य संस्कारः यदि क्रियते तदा शीघ्रफल संस्कृतग्रहः तस्य संज्ञा भवति। यदा शीघ्रफल संस्कृतग्रहः भवति सः एव ग्रहः मध्यम ग्रहः भवति, तं मत्वा मन्दफलस्य साधनं भवति। मन्दफलस्य साधनं यदि क्रियते तदा मन्दफलस्य संस्कारः अत्र क्रियते। अत्र नाम शीघ्रफल संस्कृतग्रहे मन्दफलस्य संस्कारः। तर्हि लिखतु टिप्पणी पुस्तिकायां द्वितीय पॉइंट लिखो, स्टेप लिखो भैया, दूसरा स्टेप लिखिए। फर्स्ट स्टेप इज दैट मध्यम ग्रह प्लस माइनस शीघ्रफलम इज इक्वल टू शीघ्रफल संस्कृत ग्रह। द्वितीय स्टेप भवति शीघ्रफल संस्कृत ग्रह प्लस माइनस मध्यम ग्रह। तदा किमस्ति शीघ्रफल मंदफल संस्कृत ग्रह, शीघ्रफल मंदफल संस्कृत ग्रह अनेन प्राप्त। अब यहां से भी पूछा, ये भी वास्तविक पता नहीं है। अब इसने कहा भैया ऐसा है, आपको फिर जाना पड़ेगा मंदफल के पास। कहा ना कि अरे वहां नहीं, गलत आ गए, आप तो वापिस जाओ, वहां से फिर रास्ता होगा। जैसे मम मित्रम वर्तते मुक्ति प्रसाद भूलतेल, आचार्य मुक्ति नामक यूट्यूब चैनल वर्तते, यूट्यूब चैनल तेषां सब्सक्राइबर। अब देखिए, यस्मिन् दिने कक्षा तेषां प्रकोष्ठात् मया स्वीकृता, तस्मिन् दिने तेषां सब्सक्राइबर 3,42,000 आसीत्, परन्तु अद्य 3,48,00,000 अप्रोक्सिमेट् भवति। 5,000 अधिक सब्सक्राइबर तेषां वर्तते केवल 5 दिवसेषु, नहीं 5 दिवसेषु, द्वयोः दिवसयोः मध्ये केवल 5,000। तर्हि तावदेव गति तेषां वर्तते। अतः तेषां प्रकोष्ठे गमनस्य कृते मम प्रयासः यथा विहितः, तदा सः वदति तर्हि ततः अग्रे गच्छतु। तत्र अहं गतवान्, तदा सः अन्येषां सः यदा पृष्टं तदा सः वदति भवान् अत्र गलत आ गए, समीचीनं मार्गं नास्ति, तद् मार्गं तु ततः एव गच्छति, पुनः तत्र आगमनम्। अत्रापि तद्वत् मध्यम ग्रहे सर्वादौ शीघ्रफल संस्कारः, शीघ्रफल संस्कारेण यद् प्राप्तं तस्मिन् मन्दफल संस्कारः, मन्दफल संस्कारेण यद् प्राप्तं तस्मिन् पुनः मन्दफल संस्कारः क्रियते। अतः शीघ्रं शीघ्रफल संस्कारः आदौ, मान्दं मन्दफल संस्कारः, पुनर्मान्दं पुनः मन्दफल संस्कारः, शीघ्रं शीघ्रफल संस्कारः। एतानि चत्वारि अनुक्रमेण गणना भवति। मध्ये शीघ्रफलस्यार्थम्। अब अधुना श्लोक संख्या 43 इत्यस्मिन् द्वितीय पंक्तौ क्रमः लिखितः, शीघ्रफल मंदफल शीघ्रफलम् कथं क्रियते तस्य समाधानम् अत्र श्लोक संख्या 44 संख्यायाम् अत्र उच्यते। मध्ये नाम मध्यम ग्रहे, मध्ये शीघ्रफलस्यार्धं मान्दम् अर्धफलं तथा मध्ये गृहे मंदफलं सकलं शीघ्रमेव च। अत्र यदि मध्यम ग्रह अस्ति तस्मिन् मध्यम ग्रहे शीघ्रफलस्यार्धं संस्कारः क्रियते। शीघ्रफलस्यार्धम् इत्युक्ते शीघ्रफलमानं यद् भवति तस्य मानस्य अर्धं यद् वर्तते। शीघ्रफल जितना भी आपने शीघ्रफल निकाला है उसका हाफ करेंगे, हाफ शीघ्रफलस्य हाफ कृत्वा तस्य योजनं क्रियते कुत्र मध्यम ग्रहे सर्वादौ शीघ्रफलार्धं योजनीयम्। टिप्पणी पुस्तिकायां लिखनीय। यत्र किं लिखितम्, अन्तिमे किं लिखितम् आचार्यः? शीघ्रफल संस्कृत ग्रह प्लस और माइनस मंदफल
मंदफल इज इक्वल टू शीघ्रफल मंदफल संस्कृत ग्रह, शीघ्रफल मंदफल संस्कृत ग्रह, शीघ्रफलेन अपि संस्कृतः मंदफलेन अपि संस्कृतः, अतः शीघ्रफल मंदफल संस्कृत ग्रह तस्य नाम भवति। तदा पुनः एतस्मिन् मंदफल संस्कारः, तदा तेन किं भवति, शीघ्रफल मंदफल पुनः मंदफल संस्कृत ग्रह, शीघ्रफल मंदफल पुनः मंदफल संस्कृत ग्रह भवति। पुनः अस्मिन् अस्मिन् माने पुनः शीघ्रफलस्य संस्कारः क्रियते, तदा स्पष्ट ग्रह भवति। तदा तत्र किंचित् लॉजिक वर्तते, तस्य तर्कस्य समाधानम् अत्र विहितं वर्तते। तद् समाधानं किं वर्तते, तत् समाधानं वर्तते, एतेषां क्रमः तु अत्र निर्धारितः, परन्तु सर्वमेव योजनीयं वा, तस्य कश्चन भागः एव योज्यते, तस्य समाधानम् अत्र दीयते। अत्र लिखतु, सर्वादौ लिखतु मध्यम ग्रह प्लस माइनस शीघ्र फलार्थम, तदा किं प्राप्यते, शीघ्र फलार्ध संस्कृत ग्रह, शीघ्र फलार्ध संस्कृत ग्रह। यदि शीघ्र फलार्ध संस्कृत ग्रह आगच्छति तदा तस्मिन् माने मंदफलस्य संस्कारः क्रियते। तदा लिखतु शीघ्र फलार्ध संस्कृत ग्रह प्लस माइनस मंदफलम, मंदफलार्ध। पुनः एक बार शीघ्र फलार्ध संस्कृत ग्रह प्लस माइनस मंदफलम इज इक्वल टू शीघ्र फलार्ध मंदफलार्ध संस्कृत ग्रह, तस्य नामकरणं भवति। शीघ्र फलार्ध संस्कृत अजातम, मंद फलार्ध अपि संस्कृतं जातम, यतोहि शीघ्र फलार्ध संस्कृत ग्रहे मंद फलार्ध योजनीय वा वियोजनीयम्। अवगतं न वा? अग्रे चलामः। अस्माकं पार्श्वे अधुना किम् अस्ति, शीघ्र फलार्ध मंद फलार्ध संस्कृत ग्रह अस्माकं पार्श्वे अस्ति। तदा तृतीय चरणं किम् अस्ति, प्रथमे मध्ये शीघ्रफलस्यार्धं, तदा मंदं मध्यफलं, तथा मध्ये अग्रे मंदफलं सकलं, शीघ्रमेव च तदा शकलं मंदफलं सकलं मंदफलं, सकलं नाम संपूर्ण मंदफलस्य अत्र संस्कारः क्रियते। कुत्र, शीघ्र फलार्ध मंद फलार्ध संस्कृत ग्रह इत्यस्मिन् माने सकल मंद फलम योजनीयं वियोजनीयं वा, तस्य कृते संस्कार शब्दः तत्र एक साथ एकस्मिन् स्थाने यदि प्रयुज्यते चेत् तदेव तस्य समाधानं भवितुमर्हति। यदि स्वतः पठनेन एतस्य ज्ञानं भवेत् तत्र तेषां कृते अत्र दोषः अनुभूयमानम् अस्ति एव। अत्र किमुच्यते, सर्वादौ मध्यम ग्रहे शीघ्र फलार्ध संस्कारः, तेन भवति शीघ्र फलार्ध संस्कृत ग्रह, शीघ्र फलार्ध संस्कृत ग्रहे मंद फलार्ध संस्कृत ग्रह आनयते। तेन किं भवति, तेन पुनः तस्य संज्ञा भवति मध्य ग्रह। प्रथम शीघ्र फलार्ध संस्कृत, द्वितीय मंद फलार्ध संस्कृत ग्रह यः भवति तस्य संज्ञा पुनः मंद फलं भवति, मध्यम ग्रह संज्ञा भवति। तदा तस्मिन् मध्यम ग्रहे मंद फलं सकलं, सकलं मंद फलस्य संस्कारः तत्र क्रियते। सकलं नाम संपूर्ण मंद फलम्। एतस्मात् प्राक् अर्धं मंद फलस्य योगः वियोगः वा प्रदत्तं, परन्तु अत्र किमुच्यते, मध्यम ग्रहे सकलं मंद फलं
संस्कार है। सकलम नाम पूर्णम मंद फलम। अब देखिए पहला क्रम देखिए, पहले मध्यम ग्रह है, मध्यम ग्रह में शीघ्र फलाद का संस्कार किया, तो शीघ्र फलाद संस्कृत ग्रह हुआ। शीघ्र फलाद संस्कृत ग्रह में मंदाद का संस्कार किया, मंदाद, मंदाद का जब संस्कार किया तो हमारे पास शीघ्र फलाद मंद फलाद संस्कृत ग्रह हो गया। यदि मंद शीघ्र फलाद मंद फलाद संस्कृत ग्रहे सकलम मंद फलम योजनीयम, सकलम नाम संपूर्ण मंद फलम योजनीयम तस्य साधनम अत्र अस्माभिः विहितम। तेन किं भवति, शीघ्र फलाद मध्यम फलाद संस्कृत ग्रहे सकलम मंद फलम योजनीयम वियोजनीयम वा भवतु, तथा तेन किं भवति, शीघ्र फलाद मंद फलाद शीघ्र फलाद मंद फलाद मध्यम फल संस्कृत ग्रह। एतस्य शब्दस्य आधारेणेव अत्र अस्माभिः ज्ञानं प्राप्तं यत् केषां केषां संस्काराः व्यतीताः सर्वादौ शीघ्रफलाद् तदनन्तरं मन्दफलाद् तदनन्तरं मन्दफल संस्कृतग्रहः भवति। एतेषां तदीयानां सूत्राणाम् आधारेण चतुर्था पंक्ति अत्र उच्यते। मध्यग्रहे मन्दफलं सकलं शीघ्रमेव च शीघ्रफले अपि तद्वत् यथा सकलं मन्दफलं योजितं तद्वत् सकलं शीघ्रफलम् अपि योजनीयम्। अत्र सकलं यदि मन्दफलस्य कृते अव्ययं कुर्मः तदपि सत्यं, शीघ्रफलस्य अपि तद्वत् कुर्मः तदपि सत्यम्। अतः अत्र सकलं शब्दः मन्दफलस्य कृते अपि शीघ्रफलस्य कृते अपि अत्र अस्ति। अत्रैव विरमामः। श्वः एतस्मात् अग्रे कक्षा भविष्यति। अद्यतनीय कक्षा महत्वपूर्णा वर्तते, श्वस्तनीय कक्षा अपि इतोपि महत्वपूर्णा वर्तते। कदाचित् यात्रायां भूत्वा अपि कक्षा स्वीकृतं, परन्तु यथा एकस्मिन् स्थाने उपविश्य कक्षा स्वीकरणे लाभः भवति, तदा मार्गे भ्रमणं कृत्वा तथा लाभः न भवति, परन्तु अस्माकम् अभ्यासः भवेत्, अस्माकं क्रमः मा त्यजेत् इति धिया मया रेलयाने वा भवतु मार्गे वा भवतु कुत्रापि अहं यत्र स्थितोऽस्मि ततः एव कक्षा मया स्वीकृता, यतोहि निर्बाधरूपेण सूर्यसिद्धान्तस्य अध्ययनं भवेत्। वस्तुतः स्वास्थ्य तथा समीचीनं न वर्तते। विवाह उत्सव अपि मम ज्येष्ठ भगिनी या वर्तते, ज्येष्ठतमा भगिनी या वर्तते, तेषां कनिष्ठतम पुत्रस्य विवाह अद्य भवति। अतः तस्मिन् कार्ये अपि संलग्नो भविष्यामि। अस्तु, भवतां समेषाम् आशीर्वादं मया याचते। तेषां मङ्गलकामनाय विवाह उत्सवस्य कृते मङ्गलकामना, यतोहि ततः तावत् दूरे भूत्वा आगमने क्लेशः भवत्येव, परन्तु भावना तु सर्वत्र गच्छति। अस्तु, सदास्तु। ॐ सहना भवतु सहनौ तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमो नमः।